ಎಲ್ಲರಿಗೂ ನನ್ನ ನಮಸ್ಕಾರಗಳು ದತ್ತ ಜಯಂತಿಯ ದಿನವಾದ ಇಂದು ಶ್ರೀ ಗುರು ದತ್ತಾತ್ರೇಯ ಮಂತ್ರ ಜೀವನದಲ್ಲಿ ಶಕ್ತಿ ಜ್ಞಾನ ಮತ್ತು ಸಫಲತೆ ತರುತ್ತದೆ ಮನಸ್ಸು ಶಾಂತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಆಧ್ಯಾತ್ಮಿಕ ಶಕ್ತಿ ಹೆಚ್ಚುತ್ತದೆ ಉದ್ಯಮದಲ್ಲಿ ಯಶಸ್ಸು ಬರುತ್ತದೆ ಹಣಕಾಸಿನ ಸಮಸ್ಯೆ ಕಡಿಮೆಯಾಗುತ್ತದೆ ಮಾನಸಿಕ ಹಾಗೂ ದೈಹಿಕ ಆರೋಗ್ಯ ಉತ್ತಮವಾಗುತ್ತದೆ ನೋವುಗಳು ಭಯ ಆತಂಕ ಕಡಿಮೆಯಾಗುತ್ತದೆ ಸರ್ವದೇವರ ಆಶೀರ್ವಾದವನ್ನು ಪಡೆಯಲು ಈ ಮಂತ್ರ ತುಂಬ ಉಪಯುಕ್ತವಾಗಿದೆ ಹಾಗಾಗಿ ಗುರು ದತ್ತಾತ್ರೇಯರ ಜಯಂತಿಯ ಈ ದಿನವಾದ ದತ್ತಾತ್ರೇಯರ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಮಂತ್ರ ಹೀಗಿದೆ ಬ್ರಹ್ಮ ವಿಷ್ಣು ಮಹೇಶ್ವರ ಸ್ವರೂಪಾಯ त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कार सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमः श्रीधत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः सङ्कटनाशनाय श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्या महेश्वरस्वूप त्रिमूर्ति विद्या विद्यादाय ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रधाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय सङ्कटनाशनाय नमः श्री दत्तात्रेय ङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमः सङ्कटनाक्षणाय नमः श्रीदत्तात्रेय नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्ति सङ्कटनाशनाय नमः श्रीदत्तात्रे नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमस्कार श्रीदत्तात्रेय श्वर नमः विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमुतिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय मेश्वराय नमः विद्याप्रधाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रधाय नमस्कारः सङ्कटनाशनाय श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्व त्रिमूर्ति परमेश्वराय नमः विद्याप्रधाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रधाय नमस्कार सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमु श्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः सङ्कटदाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वर विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय नमो नमः ब्रह्मविष्णुमहेश्वरस्वरूपाय त्रिमूर्तिपरमेश्वराय नमः विद्याप्रदाय नमस्कारः सङ्कटनाशनाय नमः श्रीदत्तात्रेय य त्रिमूर्तिपरमेश्वराय नमः विद्याप्रधाय नमस्कारः सङ्कटनाशणाय नमः श्रीदत्तात्रेय